अथ श्रीमद् भगवते गीता दशमोऽध्याय। श्रीभगवानुवाच अरे भ्रात त्वं पुनर्मम परमं वच शृणु यतो यतदृष्टया वक्ष्यामि यतो ये मा भावो त्वं मया सात्यन्तं प्रेम करोषि तत्परं वचं किमस्ति भगवान् इदं सर्वजगन्मयं प्रकटीकृतम् इमां वार्ता तत्त्वतो न महर्षियो विदुन् देवाश्च यतोऽहं महर्षीणां देवानां च सर्वस्य आदि यदा सर्वेषां मूलभूतं भवन्तं देवा महर्षयश्चापि न जानन्ति तदा किम् मनुष्यां जानीयो कथं च तेषां कल्याणं भवेत् यो मनुष्यो मां जन्मरहितमनाशिनं सर्वलोकानां महेश्वरं जानात्यर्थात् दृढतया मन्यते सर्वमनुष्येषु मूढतारयित सर्वमनुष्येषु मूढतारयित स सर्वपापै प्रमुच्यते भवतस्तत्परमं वचोऽहं कथं जानीयां भगवान् बुद्धिर्ज्ञानं मूढता क्षमा सत्यमिन्द्रियाणां वशीकरणं मनसो वशीकरणं सुखं दुःखमुत्पत्तिः प्रलयो भयाभयमहिंसा समता सन्तोषतपोदान यशोपयेशश्च प्राणिनामेतु विभिन्ना पृथक् पृथक् भावा मत एव भवन्ति केवलमेते भावा एव नहि किन्तु मयि श्रद्धाना भक्तिमन्तः संसारे यशमिमां प्रजा एतादृशा सप्तमहर्षयस्तेभ्योऽपि रागं भवितारः सनकादय च चतुर्दश मनवश्चापि मम मनस समुद्भूता अर्थात् तेषां सर्वेषामुत्पादक शिक्षकश्चाहमेव बुद्धादयो भावा महर्ष्यादयश्च मत एव भवन्त्येत कथने भावात् काशये यो मम विभूति योगं यो मम विभूतिं योगं च श्रद्धया दाढ्येन मन्यते तस्य मय्यचला भक्ति भवति नास्यत्र संशयो तद् दृढतया मन्तव्यं किं संसारस्य मूलकारणमहमेव चेष्टेति च संसारो मत एवेति दृढतया मत्वा मय्येव श्रद्धा प्रेम च कुर्वन्तो बुद्धिमन्तो भक्ता मामेव भजन्ति तेषां भजनं किं प्रकारकं भगवान् मन्मनसो मद्गत प्राणा येषां प्राणा मदर्थमेव भक्ता परस्परं मम गुणान् प्रभावं च बोधयन्तः कथयन्तश्च निरन्तरं सन्तुष्टा तिष्ठन्ति कुर्वन्ति च प्रेम मय्येव एतादृशानां भक्तानां कृते भगवान् किं करोति एवं सततं मयि संलग्नेभ्ये प्रेमपूर्वकं च मां भजतभ्यो भक्तेभ्योऽहं स्वयमेव तां समतां बुद्धियोगं ददामि याते मां प्राप्नुवन्ति अन्ये च किमपि करोति भक्तानां कृते भगवन् ॐ तेषामनुकम्पार्थं तेषां स्वरूपे स्थित संज्ञानजयन्मन्धकारं देदीप्यमानेन ज्ञानदीपेन सर्वथा नाशयामि। अर्जुन उवाच अहो हे भगवन् भक्तानाम् उपरि भवदीयामलौकिकीं विलक्षणां कृपां श्रुत्वाहं
गद्गद हृदयो भवामि। हे प्रभो निर्गुणा निराकारं ब्रह्म सर्वेषां परमं स्थानं परमं पवित्र भवानेव। भवान् शाश्वतो दिव्य पुरुषम् आदिदेवो जन्म विभुः। व्यापक अस्तीति देवर्षि नारदोषितो देवलो व्यासद सर्वं ऋषय कथन्ति स्वयंभवास मां प्रति कथयति। अहं यत् कथयामि तदुपरि विश्वसिषि अर्जुन। हे केशव त्वं मां प्रति यद् वदसि तत्सर्वसत्यं मन्येऽहं। हे भगवन् तव प्राकट्यं न दिव्यशक्तु देवा विदुर्न च विलक्षणमायाशालिनो दानवास। देवापि न विदुस्तदा के विदु। हे भूत भावन हो भूतेश। हे देवदेव हे जगत्पते हे पुरुषोत्तम तुम स्वयमेव आत्मानं व्यथ। अतस्त्वं याभिर्भूतिभिः सम्पूर्ण संसारा व्याप्य तिष्ठसि ताः सर्वा विभूतिः कथयितुं सर्वथा समर्थोऽसि। विभूतिः श्रुत्वा त्वं किं करिष्यसि। हे योगिन सदा चिन्तयन्नहं त्वं कथं जानीयाम। हे भगवान् केषु केषु भावेषु त्वां चिन्तयामि। अतो हे जनार्दन त्वं तावकीनां दिव्यां विभूतियोगं च विस्तरेण पुनः कथय। यतस्त्वामृतमयं वचनं श्रुत्वा मम तृप्तिः न जायते। श्रीभगवानुवाच एवमेव अहमात्मानं दिव्यां विभूतिः संक्षेपिणीं त्वं कथयिष्यामि। यतो भरतश्रेष्ठ मम विभूतीनां विस्तारस्य नास्यन्तम् अन्तः। भवस्तथा दिव्यां विभूतय का भगवान्। हे गुणाकेश सम्पूर्ण प्राणिनामादौ मध्यन्ते चाहमेवास्मि। प्राणिनामन्तःकरण आत्मरूपेणाप्यहमेवासि। अदितिपुत्राणां विष्णु वामन प्रकाशमानानां वस्तूनां सुमानं किरणमानं सूर्यसामेव। मरुतां तेजो नक्षत्राणाम् अधिपति चन्द्रमा चास्मि। वेदेषु सामवेद देवानाम् इन्द्र इन्द्रियाणां मनः प्राणिनां चेतना प्राणशक्ति चाहमस्मि। रुद्राणां शङ्कर यक्षरक्षसां कुबेर वसुमग्निं शिखरिणां पर्वतानां मेरुरमस्मि। हे पार्थ पुरोधसां मुख्यं बृहस्पतिं मम स्वरूपं विद्ध। भवतु अन्यका विभूतय सेनापतीनां कार्तिकेय जलाशयानां चाहं समुद्रोऽस्मि। महर्षीणां भृगुवाणीनां शब्दानाम् एकाक्षरं प्रणव सर्वेषां यज्ञानां च जपयज्ञः। स्थावराणां चाहं हिमालयोऽस्मि सर्ववृक्षाणाम् अस्वस्थो देवर्षीणां नारद गन्धर्वाणां चित्ररथ सिद्धीनां च कपिलो मुनिरहमस्मि। अश्वानामृतेन साकं समुद्रात् प्रादुर्भवमोच्चै स्रवसमस्वम्। गजेन्द्राणां मैरावतनामकं करीणं मनुष्याणां च राजानां मद्विभूति विजानीहि। पुनश्च का विभूतय मन्येतां भगवान्। अस्त्रशस्त्राणां वज्रं धेनूनां कामधेनुश्चाहमस्मि। धर्मानुकूल सन्तानोत्पादक कामोऽहमस्मि। पृथिव्यां विचरतां सर्पाणां वासुकीरं जले निवसतां नागानां शेषनाग। जलचर जन्तूनां अधिपति वरुणः पितॄणां मरिमा शासकानां यमराजश्चाहमस्मि।
दैत्यानां भक्त प्रह्लाद गणयतां कालः पशूनां सिंह पंक्षीणां गरुडाश्चामस्मि पवित्रकारणानां वायु सहस्रधारिणां राम जलजन्तूनां मकर प्रवाहतां स्रोतसां गङ्गामस्मि भवाचान्यत्रं केषु केषु हे अर्जुन सर्गाणामादिमन्त्यानां च अहमेवास्मि विद्यानाम् अध्यात्मविद्या परस्पर शास्त्रार्थकर्तॄणां तत्त्वनिर्णयको वादोऽहमस्मि अक्षराणां मकार समासनां द्वन्द्वसमासोच्य कालार्थात् तत्कालानामपि महाकाल सर्वतोमुखदाता चाहमस्मि पुनर्भवान् केषु केषु रूपेषु सर्वरो मृतो भविष्यताम् उत्पत्त्येस्तु चाम् त्रिजाति सुकीर्ति श्रीवाक स्मृति मेधा धृति क्षमा चाहम् गीयमानानां श्रुतीनां प्रियसाम छन्दासां गायत्री द्वादश मासेषु मार्गशीर्षोऽहम् षडऋतु वसन्त स्थलयतामहं द्यूतं तेजस्विनां तेज विजित्रीणानां विजय व्यवसायिनां व्यवसाय निश्चय सात्विक पुरुषाणां सात्विको भागोऽहम् भूयसम्भवतं कानिरी स्वरूपाणि भगवान् वृष्णिसम्भवानां वासुदेव पाण्डुपुत्राणां धनञ्जय अर्जुन मुनीनां वेदव्यास कवीनां शुक्राचार्य तमयतां दण्ड विजगीषूणां नीतिगोपनीयेषु भावेषु मौनं ज्ञानवतां च ज्ञानमहम् अन्ये च किं वच्म्यं निखिलप्राणिनां बीजं निर्विकारकारणम् अहमेव यतो अर्जुन कश्चिदपि प्राणी मां विना नास्ति चराचरोऽहमेव इत्याशय किं भवतात्मनं सर्वविभूतय कथिता न हि परन्तप मम दिव्यानां विभूतीनाम् अनन्त पारावर नास्ति मया तव समक्षम् आत्मानां विभूतीनां विस्तार संक्षेपणं कथित यतोह आत्मानं विभूति पूर्णरूपेण कथयितुं न शक्नोमि तथापि भवतो विभूतीनां मुख्यत्वेन क परिचय संसारेषु यद्यद् ऐश्वर्ययुक्तं शोभायुक्तं बलयुक्तं च वस्तु वर्तते तत्सर्वं मम तेजस योगस्य कस्माचित् चिदांशात् उत्पन्नं सम्भवं विद्धि अरे भ्रातरहं सम्पूर्ण जगत् अनन्तकोटि ब्रह्माण्डानि स्वकीये अनेकांशेन परिव्याप्यं तपं सम्मुखे हस्तयो स्तोत्रं रश्मि चिक्रीत्वा तवाज्ञा पालयन् स्थित अतस्त्वादिकं ज्ञातेनं किं न किमपि ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम 10मो अध्याय। ओम श्री परमात्मने नमो नमः।